ह्यमावह जीवनं च दिशो दिशा। दुर्गा लक्ष्मी सरस्वती देवताभ्यो नमः। दीपं दर्शयामि। मधुवातारुतायते मधुक्षरं तिसिन्धवः। माध्वेर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुम्रजः। मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः। माध्वेर्गावो भवन्तु नः। मधु मधु मधु। ओदनमुद्ब्रुवते परमेष्टि वा एषः। यदोदनः परमामेवैनग्श्रियं गमयति। यन्तु नदयो वर्षन्तु पर्जन्याः। सुपिप्पलावोषधयो भवन्तु। अन्नवतामोदनवतामामिक्षवताम्। एषा गुं राजा भूयासं प्रजापते नत्वते तान्यन्यो विश्वा जातानि परिता बभूव। यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्स्यामपतयोरयीनाम्। देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् निवेदयामि। आचमनीयं समर्पयामि। अमृतफलं नालिकेरकण्ठं निवेदयामि। पूगीफलसमायुक्तं नागवल्लीदलैर्युतं